अथ श्रीमन्नारायणीयम् चतुर्विंशतितमं दशकं प्रह्लादचरितवर्णनम् हिरण्याक्षे पौत्रीप्रवरवपुषा देवभवता हते शोकक्रोधग्लपितधृतिरेतस्य सहजः हिरण्यप्रारब्ध कशिपुरमराराति सदसि प्रतिज्ञामातेने तव किल वदार्थं मधुरिपो विधातारं स खलु तपसित्वा न चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगात्यैरनुगणम् वरल्लब्ध्वा दृप्तो जगदिह भवन्नायकमिदं परिक्षुन्दन्निन्द्रात् दहरथ दिवन् त्वामगणयन् निघन्तुं त्वां भूयस्तव पदमवाप्तस्य चरिपोः बहिर्दृष्टेरन्तर्धृतहृदये सूक्ष्मवपुषा नदनुच्चैरत्राप्यनिखिल भुवनान्ते च मृगयन् भियायातन्मत्वा स खलु जितकाशी निववृते ततोऽस्य प्रह्लादः समजनिसुतो गर्भभवसौ वसतौ मुनेर्वीणापाणे प्रधिगत भवत् भक्तिमहिमा यासे सासैव स वै सात्यादैत्य शिशुरपि समेत्य त्वयि रतिं गतस्त्वद्भक्तानां वरद परमोदाहरणता सुरारीणां हास्यन् तव चरणदास्यन् निजसुते सदृष्ट्वा दुष्टात्मा गुरुभिरहिषक्चिरममुम् गुरुप्रोक्तं चासा विदमिदमभद्राय दृढमित्यपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृधे अदीदेषु श्रेष्ठं किमिति परिपुष्टेऽथ तनये भवद्भक्तिर्वर्या मभिगदति पर्या कुलधृतिः गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् वधोपायानस्मिन् व्यथनुत भवत्पादशरणे सशूलैराविद्धः सुबहुमथितो दिग्गजगणैः महासर्पैदष्टोऽप्यनशनगराहारविधुतः गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन्नै त्वयि न्यस्तात्मत्वात् किमपि न निपीडामभजत ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः गुरुत्यातद्गेहे किल वरुणपाशैस्तमरुणत् गुरोश्चासान्निध्ये स पुनरनुगान्धैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत् पिता शृण्वन् बालप्रकरमखिलन् त्वत्स्तुतिपरं रुषान्दः प्राहैनं कुलहतकस्ते बलमिति बलं मे वैकुण्ठस्तव च जगतां चापि सबलं स एव त्रैलोक्य सकलमिति धीरो य मगधीत्
अरे क्वासौ सकलजगदात्मा हरिरिति प्रभिन्ते स्मस्तम्भं चलितकरवालोदिति सुतः अतः पश्चाद्विष्णु न हि वदितुमिशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम् इति श्रीमन्नारायणीये चतु प्रह्लादचरितवर्णनम् चतुर्विंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं पञ्चविंशतितमं दशकं नरसिंहावतारवर्णनम् स्तम्भे घट्टयतो हिरण्यकशिपो कर्णौ समाचूर्णयन् आगूर्णजगदण्डकुण्डकुहरो घोरस्तवाबूद्रवः श्रुत्वायङ्खिलदैत्यराजहृदये पूर्वं कदाप्यश्रुतम् कम्पं कश्चन सम्पपातचलितो यम्बोजभूर्विष्टरात् दैत्ये दिक्षु विसृष्टचक्षुषि संरम्भिणि स्तम्भतः सम्भूतन्न मृगात्मकन्न मनुजाकारौ वपुस्ते विभो किं भीषणमेतदद्भुतमिति व्युद्भ्रान्तचित्ते सुरे विस्फुरद्दवरु धवलोग्ररोम विकसत् भस्मा समाजृम्भताः तप्तस्वर्णसवर्णघूर्णदति सूक्षाक्षं सटाकेसरक् प्रोक्तं पप्रनिकुम्भिताम्बरमहो जीयात वेदौ वपुः व्यातौ व्याप्तमहादरी सखमुखं खड्गोग्रवल्गन्महा जिह्वा निर्गमदृश्यमानसुमः दंश्रायुगोष्ठामरम् उत्सर्पद्वलिभङ्गभीषणहनु हृत्वष्टवीर्यस्तर ग्रीवं धीवरदोषतो गतक्रूरांशुदूरोल्बणम् व्योमोल्लङ्घि गणागणोपमघन प्रध्वाननिर्धावित स्पर्धप्रकरं नमामि भवतस्तन्नारसिंहौ वपुः नूनन् विष्णुरयन्निहन्म्यमुमिति भ्राम्यद् गदाभीषणम् दैत्येन्द्रं समुपाद्रवन्तमधुथा मधुथा दोर्भ्यां पृथुभ्यां ममुम् वीरो वीरो निर्गलितोऽथ खड्गफलकौ गृह्णन् विचित्रक्षमा व्यावृण्वन् पुनरापपात भुवन ग्रासोद्यतन्त्वामहो भ्राम्यन्तन्दिति जादनं पुनरपि प्रोद्गृह्य दोर्भ्यां जवात् द्वारे थोरुगे निपात्य नखरान् व्युत्थाय वक्षो भुवि निर्भिन्दन्नदिगर्भनिर्भरगलत् बद्धोत्सवम् पायमुदैरयो बहुजगत् संहारि सिंहारवान् त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तोन्नमद्वश्मणि प्रत्युत्पत्य समत्तदैत्यपटलिन् शाकाद्यमाने त्वयि भ्राम्यद्भूमिविकम्पिताम्बुधिकुल व्यालोलशैलोत्करम् प्रोत्सर्पत्कचरञ्चराचरमहो दुःस्थामवस्थां ददौ
तावन्मांसवपाकरालवपुषं घोरान्तरामाद मा तावन्मांसवपाकरालवपुषं घोरान्त्रमालाधरम् त्वां मध्ये सभमिद्धकोपमुषितौ दुर्वारगुर्वारवम् अभ्येतुन्न शशाक कोऽपि भुवने दूरे स्थिता वीरवः सर्वे शर्वविचिञ्च वासवमुखाः प्रत्येकमस्तोषत भूयोऽभ्यक्षत भूयोऽभ्यक्षतरोक्षधाम्नि भवति ब्रह्माख्यया बालके प्रह्लादे पदयोर्रमत्यपभये कारुण्यभाराकुलः शान्त शान्तस्त्वङ्करमत्यमूर्ध्नि समधास् स्तोत्रैरथोद्गातयतः तस्या कामधियोऽपि ते निथवर लोकाय चानुग्रहम् एवन्नाटित रौद्रचेष्टित विभो शीतापनीयाभिदश श्रुत्यन्तस्फुटगीत सर्वमहिमन् अत्यन्त शुद्धाकृते तत्तादृङ्निखिलोत्तरं पुनरघो कस्त्वां परोल्लङ्घयेत् प्रह्लादप्रिय ये मरुत्पुरपते सर्वामयात् पाहि माम् इति श्रीमन्नारायणीये नरसिंहावतारवर्णनं नाम पञ्चविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।